కరుణాకర విష్ణు స్తోత్రం. చాంతాని తాని నిఖిలాని మహాంతి నూనమాంగాసి మే ప్రణత పాలన తత్పరేణ ఎత్తేన నాథ భవతో విముఖత్వ రూపమాగోపి హంత వికలస్య మమ క్షమస్వ. యన్నాథ హంత సతతం విపదాకులేన త్వత్పాదయోః ప్రణమనం న మయా వ్యధాయి విస్మృత్య సంప్రతి చిరాయ మమైతదాగస్తాం సన్నిధేహి కరుణామయి దీనబంధో. నిర్వ్యాజమార్త పరిపాలనదీక్షితత్వం పాష్మాంతకృత్వమచిరాంచ సమన్నికామం కార్యా తథాపి వినతే నతిమాత్రతః స్రాత్ సంతుష్యతా మయి దయైవ విభో త్వయాద్యా సర్వేషు పాతకపరేషు పరం ప్రసిద్ధం మాం త్రాయసే యది శరణ్య తదైవ నాథ. పాపీయసామి సుకృచ్చరణం గతానాముద్వార దీక్షితతయా ప్రతితోసి భావి కేనామపాతకృతో భవతాద్య యావన్ నైవోద్ధృత యది గతా శరణం కదాచిత్. కింత్వేషు హంత మహితస్య దయానిదే మే సంతారణావసర ఏష యశోభిలాషిన్ విశ్వంబరస్య కరుణావరణాలయస్య సర్వేశ్వరస్య మహితస్య యశాస్వినాం తే ఆర్తేష్వనన్య శరణేషు ననాథ సంప్రత్యేవం విదత్వముచితం బత మాతృదేషు త్వత్సమ్ముఖే విలపతామపి మాదృశానామార్తి నిహత్య న యతః శివమాదదాసి. హా దీనబంధురపి సన్ భగవన్ విభో తదంతోసి హంత బధిరోసి జడోసి కిం వా. హా నాథ దీన జనతైక శరణ్య హంత కిం నామ మాం స్వశరణం పరిపాసి నాద్య. को वाकिलेषु भुवनेषु मदन्य आर्तो यं नन्दयन् वितरितासि निजाममिख्यां कर्मानुसारि फलदानविदौ समर्थैरन्ध्रैर्दयालुभिरपि त्रिदशैर्हतानां नाथ त्वमेव शरणं तनुमादृशानां सर्वेश्वरस्य करुणांश्च यत्परोऽस्ति. किं नाम मां न परिपासि दयाविधान किं हन्त वा त्वमपि कर्ममुखप्रतीक्षः चेदेवमेव बत तर्हि चिराय लोके निर्व्याजपालन परत्वमुपाकृतं स्याद. नानाविधानि वृजिनानि मया महान्ति कामं कृतानि यदपि त्रिदशादिनाथ. श्रीमन्नथापि शरणागतवत्सलत्वसंभावनाय परिपाहि समाश्रितं मां. मामन्तरेण भुवनेष्वखिलेषु कश्चिन्नैतस्य हन्त पतितस्य समाश्रयोऽन्यः. इत्येव नाथ परिपाहि दयानिधान कर्माणि विस्मर चिराय कृतागसोऽपि आर्तो न कुत्रचन कश्चन ते मदन्त्यस्तावृग्जनातिहरणे च परस्त्वत्. सम्प्रत्यतापि भगवन् किमु मां न पासि किं वा न पश्यसि चिराय यशो महत्त्वं. त्वामाश्रितोऽहमिति नाथ परं निशम्य पापीयसोऽपि बत नः परिपासि सद्यः. तस्मात्ममेव भुवनेष्वखिलेषु विश्वद्मुख्यो मतोऽसि शरणागतवत्सलानां. त्वामाश्रितोऽस्मि परिपालय दीनबन्धो इत्येव दुष्कृतवमतामपि मादृशानाम् आकर्ण्य जातु परिदेवनमीश सदो रक्षस्त्वमेव महितकरुणाकरेषु अग्रेसरा. यदपि दारुणा दुष्कृतानि सन्तन्वतां द्रुमवयि तदपि प्रपन्नाः इत्येव मादृशजनान् परिपासि यत्त्वं विश्वक्तदेव भगवन् प्रतितः शरण्यः. त्राणोचितानि सुकृतानि किमस्य कामं दद्यानि किन्तु दुरितान्यतवेति नाथ. चेचिन्त्यये पतितपावनमादृशानामभ्यर्थना तव च वत्सलता मृषैव. यद्यत्यतीव पतितोऽस्मि दयानिधान सम्प्रत्यतापि भवतः शरणं प्रपन्नः. तस्मात् शरण्य भवता परिरक्षणीयो जानेऽन्यथा मम कदापि न रक्षणं स्यात्. कुत्रापि हन्त पतितो न मतो मदन्यः सत्यं तथापि भवतः शरणं प्रपन्नः. एवं स्थितो मम निराकरणं चिराय संरक्षणं सपति वा बत नाथ युक्तं. भुक्तानि पातकफलानि चिरात् बहूनि नेतः चरं किमपि भोक्तुमहं समर्थः. त्वं दीनबन्धुरिति नाथ जगत्सु विश्वख्यातोऽसि यत् पतितपावन पाहि तस्मात्. मृत्योकरालवदने पतितोऽहमद्य यावत् प्रकामममरेशं वितेरदीनः. अप्येन्त्यहन्त भवतोऽभिमुखं कथञ्चिद्यत्यद्य शर्म्य न लभेय ततो यशः किम्. अन्याश्रितो यदि विभो यदि वा निरागाः
स्यान्निर्भयो जगति हन्तः भवादृशानां किं तेन किञ्चिदुदितं करुणानिधित्वं कित्वा महत्सु महिमा महितों शतोऽपि कुर्वन्ननाथपतितोद्धरणं समन्ताद्लोके महत्त्वमुपयाति दयानिधीनां मामुद्वरिष्यसि न यदि नाथ सद्यः किं हन्त तर्हि महिमा विमलस्वदीयः यन्मादृशानपि सुदुष्कृतिनोति दीनान् मत्वा समुद्धरसि मञ्चु समन्ततस्त्वं तद्दीनबन्धुरिति नाम तव त्रिलोक्यां स्थाने शरण्य भगवान् नितरां प्रसिद्धं विश्वम्भरोऽसि यदि मामपि तद्विपर्षि साहाय्यमाचरसि मे यदि दीनबन्धुः यत्पावनस्तदिति नाथ पुनासि नेदं चित्रं स्वानामहिमानुमशन्ति सर्वे यद्यागमिष्यमगहं शरणं तवाहं त्वं नाथ यद्यदहरिष्य इमं शरण्य उद्धृत्य सम्प्रति यशो लभसे स्म यादृक् किं तादृशं कथयनाथ ततोऽन्यथापि सत्यं यदि त्वमसि माधव दीनबन्धु किं मां कर्तयसि हन्त पुनः पुनस्त्वम् एवं विलापिनि जने कृपणोऽपि सद्यः सम्पद्य साधु मृदुतां करुणां तनोति यावत् समं करुणया परिरक्षकत्वं साधारणोऽपि भजते यदि कीर्तिलिप्सुः विश्वम्भरत्वमहितः पुनरेतमेवं व्यापादयस्यः तत्त्वमिव त्वमेव सर्वेऽप्यमी तव वशे जगदीशसितार पुंसां शुभाशुभविदौ प्रभवो भवन्ति तस्मात्ममेव बत तत्तबाकृतस्य मादृग्जनस्य शरणैषिणा आश्रयोऽसि पाया यदि त्वमपि नातन पीड्यमानं तेस्तैः परस्य चरितेकदृशां प्रसिद्धैः लोकशरणं शरणं बत कस्य यायात् को वा भवेत् पतितपावनदीनबन्धुः व्याधादयोऽपि भगवान् विहितापराधाः सन्तारिताः सपदि हन्त यदा दयालो एकाकिनं पुनरिमं परिपीडयं स्त्वं तत्तां निजां किमु निराकुरुषे चिरं न दीनोऽसि दीनदयितोऽसि शुद्धदुःखितोऽस्मि दुःखान्तकस्त्वमसि नाथ सुदुःखितानां पंपासि पावनकृतां प्रथमोऽसि नित्यं तन्मां प्रभो झटिति पालय पावयाद्य कर्मानुसारमशुभं च शुभं च भोग्यं सर्वस्य दैवनियतं जगतो न चित्रं भूयोऽपि भूयः पतितपावननाम यत्ते तन्मां मुनिः च कृतार्थयतामभिख्यां सर्वार्थपूर्तिकरणे बहवः प्रसिद्धाः कल्पाद्रुमप्रभूतयः शरणागतानां हेनाथ यद्यत्त बिभर्षि पराङ्गमुखां स्वमेतां दृशास्तादिसि सत्यमतु गृहीता नाथ त्वमेव यदि सर्वजगन्मयस्तन्मां पीडयन् किमु न पीडेसि स्वमद्य चेत्त्वं पुनर्बत जगद्गत एव कच्चित् किं तर्हि भोस्तदपि कर्मभुजः शुभोच्छा विश्वं समुद्वरसि सर्वमपि त्वमीश तन्मां समुद्वरसि किं न दयानिधान विश्वम्भर त्वमपि कर्ममुखप्रतीक्षस्तत् किं प्रभुत्वमनुकम्पविदौ त्वदीयम्।